गुरुभ्यो नम हरि ओं अथ तृतीय महिषासुरव अथ ध्यान ॐ उज्जद्भानुसहस्रकान्त्यमरुणक्षोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्द श्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे अरविन्दस्थिताम् ॐ ॐषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानेश्चिक्षुरः कोपाद्ययौ योऽध्यमाथ अम्बिकाम्ब स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैववाजिनां इछेदच्चनु सज्जोजातिम विव्याधात्रु छिन्नधन्वा नशुगै सच्छिन्नधन्वा विरथो हताशो हतसारथि अभ्यदेवीं खड्गर्मसुर सिंह आहत्य खड्गे नीक्षणारेण मूर्धन आ जघानुजीमप्ये वेगवान्न तस्या खगो भुज प्राप्यप अलं रुपमं धरा ततो जग्रा हशुलम्स कोपदा कोपदा रुणालोचना हां चिक्षे पञ्चतदस्तत्तु भद्रकाल्यम महासुरा द्वाद्वल्यमानं ते जो भी रवि विंबा मिमां बरात देवी शुलमा वंचदा तेरा तच्छदा हां स च जमहासुरा हते तस्मिन महावीर्ये महिषस्य चमोपतौ आ जगा मगजारूढश्च अमरस्त्रिद सार्दनः सोपी शक्तिं ममोचात् देव्यास्ता अंबिकाकृतम हुंकाराभितां भूमौ पादयामासनिष्प्रभां भग्नां शक्तिं निपतिताम् दृष्ट्वा क्रोधसमन्वितः चिक्षेपजामरशूरं बाणेस्तदपि चाच्छनः ततहा सिंहः समत्वत्या गजाकंभांतरे स्थितः बाहुयुध्देन योधी युद्धे, तेनो छैस्त्रिदशारिणा युद्धमानो तदस्तौतु तस्मान् गतौ युधाते अति सौरभद्धौ प्रहारै रतिदारुणैः ततो वेगात् उत्पत्य निपत्य समरगा रामरगानिना करप्रहारेण शिरश्चमरस्य पृथक्कृतम् उद्दोग्रश्चरणे देव्या शीलावृक्षादिशिलावृक्षादिशिर्हतः दन्तमुष्टितलश्चैव करालश्च निपातितः देवी क्रुद्धागदापातैर्चूर्णयामास चोद्धतं बाष्प बाष्कलं छिन्द्यपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव जमहा हनुम् त्रिनेत्रा च त्रिशूलेन जघानपरमेश्वरी बिडालसंज्ञा बिडालस्यासिनाकार्या ಪ್ರಯಾತ ಪಾತಯಾಮಾಸ ವೈಶಿರ ದುರ್ಧರಂ ದುರ್ಮುಖಂ ಶರೈರ್ ನಿನ್ನೇಯಮಕ್ಷಿಯಮ್ಮ ಏವಂ ಸಂಕ್ಷೀಯಮಾಣೇ ತು ಸ್ವಸೈನ್ಯೇ ಮಹ ಮಹಿಷಾಸುರ ಮಾಹಿಷೇಣ ಸ್ವರೂಪೇಣ ತ್ರಾಸಯಾಮಾಸ ತಾನ್ ಗಣಾನ್ ಕಾಂಶಿತ್ तुण्डप्रहारेण सुरक्षे प्रत्यस्थापरां लांगूलतादिदांष्ठान्यां शृंगाभ्यां च विदारितां वेगेरेकाशुदपरां नादेन भमणेन च निश्वास पवनेरान्यां पादयमासभूतले निपाच्छ परमाथानेकमभ्यधावतसोसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रेतको तो अंबिका सोपी महावीर महवीर्य कुछ खुरक्षुमीत शुंगाभ्याचाशेपनना चेग्रमण विक्षुण मही तस्या विशीर्षत लांगूलेनाहत प्लयायास हृद शुंगन्ना खंडम खंडम यूर्घना श्वासानीलास्ता शतशो निपतेर्नभसो अचला क्रोधसम अवदम तं महासुरं दृष्ट्वा सा जंडिका कोपं तद्द्वदाय तदा अकरोत् साक्ष्पत्वा तस्य वैपाशं तं बबन्धा महासुरं तत्या जमाहिषं रूपं सोपे बुद्धो महामृते तदस्य अभवत् सद्यो यावत् तस्यां विकासिरः छनत् तेतावत् पुरुषः खड्गपाणि दृष्टयत तत एव आशुरोषं देवी चिच्छेद सहायकैः तम खटगचर मनासार धम्मता हा सो अभून महागजा हा करे नचे महासिंह तम जकर्ष्ट जगर जच कर्ष्ट कर्ष्ट करम देवी खड्गे ननीरंग तता ततो महासो रोभुयो माहिष्म ओपुरास्थिता हा तथाये वक्रोप्यामास त्रेयो सचराचरम सदा क्रुद्धा जगन्माता चंडिका पानमुत्तम पपो हाँ पुनः पुनः जहांसुणालोचना ननर्दचाहासो बलवीय मदो विषाणाभ्या चक्षेप चंडिका प्रतिमूधरा साजतान्हितास्तेन चूर्णय ते शोत्त्क उवाचत वे मदोद्धूत अखरागाकुलाक्षरम् ओं देवी उ गर्ज गर्ज क्षण मूढ़ मधु यत्त्प्युवाम्यह मैंहतेत्र गर्जिष्यशुदे ओम ऋषिवाच मुक्ता सुत्त्पत्सारूढ़ा तम महासुरम पादेनाक्रम्य कंठे च शूल नैन माताड़ तदस्व तदा निज मुखादा अर्ध निष्क्रांत एववासीव्याेण संवृता अर्ध निष्क्रांत एवासो युम महासुर तया महासिना दिव्या शिश्छिपाति ताहांत तो दैत्यसैन्यं ननाषदत प्रहस्यंच परम जगमु सकला देवता गणाः तुष्टो उपस्तां सरादेवी सहदेव्ये महश्वभिः जगुर गंधर्वपतयो नन्रत्तु उच्चाप्सरो गणाः इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः सत्या संतु यजमानस्य कामाः हरिः ओम्